राम जय जय राम। श्रीरामाष्टोत्तरशतनामस्तोत्रम्। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि। वैदेहीसहितं सुरुद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते त्वत्तं मुनिभ्यः परं व्याख्यातं भरताभिपरिवृतं रामं भजे श्यामलम्। श्रीरामो रामभद्रश्च रामचन्द्रस्य शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शरणात्राणतत्परः वाली प्रमदनो वाग्मी सत्यवाक्यस्य विक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसल्येयकरध्वंसी विराधवरपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः सप्तसालप्रवेत्ता च दशग्रीवशिरोहरः जमनग्नमहादर्पदलन ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहान्त त्रिमूर्ति त्रिगुणात्मकः त्रिविक्रमास्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यवर्तनः आल्यासापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रुक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महाधारः सुग्रीवेप्सितराज्यदः सर्वपुण्यादिकः फलः मृतपर्वाघनाशनः आदिपुरुषः परमपुरुषो महापुरुष एव च पुण्यदयो दयासारः पुराणपुरुषोत्तमः स्मितवक्राः पूर्वभाषी मितभाषी च राघवः अनन्तगुणगम्भीरो धीरो दत्तगुणोत्तमः मायामानुषचरित्रो महादेवादिपूजितः श्वेतकृज्जितावाराशिः सर्वतीर्थमयो हरिः श्यामाङ्गसुन्दरशूरः पीतवासाधनुद्धरः सर्वयज्ञातिपो यज्वा जरामरणवर्जितः विभीषणप्रतिष्ठाता सर्वावगुणवर्जितः परमात्मा परब्रह्म सच्चिदानन्दविग्रह परञ्ज्योति परन्धाम पराकाशः परात्परः पारेशः पारगः पारः सर्वदेवात्मकः परः इति श्रीरामाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। हरे राम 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 हरे हरे। जय वीर हनुमान जय वीर हनुमान जय जय वीर हनुमान।